पंचामृत स्नानम् आप्यायस्व समेतते विश्वतः सोमवृष्णीयं भवावायस्य संगते। श्री विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः। इति क्षीरेण स्नपयामि दधिक्रावण्णो कार्यं जिष्णोरस्वस्य वाजिनः सुरभिणो मुखाकर्पण आयुगं शीतार्षत् इति दध्नात् स्नपयामि। शुक्रमसि ज्योतिरसि तेजोसि देवो वस्सवितोत्पुना त्वच्छिद्रेण पवित्रेण वसो सूर्यसरश्मिभिः इति आज्येन स्नपयामि। मधुवातारतायते मधुक्षरन्ति सिन्धवः मार्वीर्नः सन्तोषधिः मधुनक्तमतोषसि मधुमत्पार्दिविगमृजः मधुदौर्यस्नः पिता मधुमानो वनस्पतिर्मधुमागुम्मस्सु सूर्यः माद्दीर्घावो भवन्तु नः इति मधुना स्नपयामि। स्वादुः पवस्य दिव्याय जन्मने स्वाधुरिन्द्राय सोहवीतु नाम्ने स्वाधुर्मित्राय वरुणाय वायवे बृहस्पति मधुमामधाभ्य इति सर्करेण स्नपयामि। यः फलनीर्या फला पुष्पायाश्च पुष्पणीः बृहस्पतिप्रसूतास्तानो मुञ्जन्तगहो सः इति फलोदकेन स्नपयामि। विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः। पंचामृत स्नानानन्तरं शुद्धोदक स्नानं समर्पयामि। आपोहिष्ठामयो भवस्तानुमुर्जे दधातनामहे रणाय चक्षसे योऽवश्यवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मता आपोजनयधाचनः। विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः। पंचामृत स्नानानन्तरं शुद्धोदक स्नानं समर्पयामि। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाज्ञकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवेशेन। ओं नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शिंगाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च अनियसे च नमो वृक्षेभ्यो अरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः षष्ठ्याय च पेन्याय च नमः सिकत्याय च प्रवाह्याय च। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्वां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभोद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। वराङ्कुशोपासनभीतिमुद्रां घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। हिरण्यपात्रं मकरोः पूर्णं ददाति मुकुभ्यो दानीति एकदा ब्रह्मणोपहरति एकदैवैजमानाय तेजो ददाति सम्राजं जगराजं च विश्वेर्याजनो बुधे लक्ष्मीदास्तस्यामुखेतयामादकं सुधामति सन्ततस्यैरस्तु समस्तसन्मङ्गलानि भवन्तु नित्यस्यैरस्तु नित्यमङ्गलानि भवन्तु। मंडपसिद्धावाय सर्वाभ्यो देवताभ्यो सहित श्री महामाया शिवाचंडिका पंचायत देवता सहित कार्तिक मासोत्सवांगत्वेन आवाहित सर्वाभ्यो देवताभ्यो सहित श्री गणपति सुब्रह्मण्य धर्मशास्त्रा सहित विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः। कर्पूर आनंद नीराजनं दर्शयामि। आनंद नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि। नमस्करोमि नमः पार्वतीपतये हर हर महादेव हर शंभो शंकर श्रीमद्रमारमण गोविंदो हरि।